ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं श्रीमहालक्ष्मी नमः। आदिलक्ष्मी नमस्तुभ्यं सर्वशक्तिस्वरूपिणी। गृहं देहि फलं देहि धान्यं देहि सुरेश्वरी। ॐ ह्रीं श्रीं ह्रीं आदिलक्ष्मी नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं श्रीमहालक्ष्मी नमः। आदिलक्ष्मी नमस्तुभ्यं सर्वशक्तिस्वरूपिणी। गृहं देहि फलं देहि धान्यं देहि सुरेश्वरी। ॐ ह्रीं श्रीं ह्रीं आदिलक्ष्मी नमः।